श्री महागणपतये नमः। ॐ श्री महागणपतये नमः। ॐ अस्य श्री महागणपति सहस्रनामस्तोत्रमन्त्रस्य महागणपतिः ऋषिः अनुष्टुप् छन्दः महागणपतिर्देवता। गं बीजं हुं शक्तिः स्वाहा कीलकं चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजानन भीमः प्रमोद आमोद शूरनन्दो मदत्कटः हेरम्बः संवरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीरुर्मेघनादो गणञ्जयः विनायको विरूपाक्षो धीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः सालकः संमितो मितः कुष्माण्डसामसम्भूतिर्दुर्जयो धुर्जयो जयः भूपतिर्भुवनपतिर्भूतनां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणि कविः कवीनां ऋषभो ब्रह्मणां ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मय पुरन्तस्थ सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धुसलिलः पुषदन्तभिः उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः तदैत्यश्रीपादहति जितक्षितिः सद्यो जाता शरणमुञ्ज मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणिनाद प्रतिष्ठितः स्वरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डराजः खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदशनो भालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थ पुरुषो गजकर्णकः गणाधिराज विजय स्थिरो गजपतिध्वजी देवदेवः स्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादं नादभिन्नबलाहकः वराहाराधनो मृत्युञ्जयो व्याघ्रजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभुः शम्भुतेजः शिवशोकहारि गौरी सुखावः उमङ्गमालजो गौरी तेजोभुः स्वर्धुनिभवः यज्ञकायो महानादो गिरिभस्माशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ब्रह्माण्ड कुम्भशिद्व्योमो भालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषज्ञर्कसो मदृक् गिरीन्द्रैकारदो धर्मा धर्मश्च सामबृंहितः ग्रहर्क सदशनो वाणी जिह्ववासवनाशिकः कुलाचलं सहसमार्क घण्टो रुद्रशिरोधरः नदी नदाभुजः सर्पाङ्गुलिकतारकानखः भ्रूमध्य संस्थितकारो ब्रह्मविद्यामदोत्कटिः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थ यक्षगन्धर्व रक्षकिन्नरमानुषः पृथ्वीकाटिः सृष्टिलिङ्गः शैलरुद्रस्र। सहस्रजानुकः पातालजङ्घमोनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालान्निश्चलाः हृत्पद्माकर्णिकाशाली वियत्केली सरोवरः सद्भक्तध्याननिगडः भुजवारी निवारितः प्रतापी कश्यपसुतो गणपो विष्टपिबली यशस्वी धार्मिकः स्योजः प्रथमः प्रथमेश्वरः चिन्तामणि द्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्रशिरो धृतपादो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः सकामदायिनी पीठः सुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यनित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः उन्नतप्रपदो गूढगुल्फसंवृत्तपार्षणिक पीनजङ्घः शिष्टजानुः स्थूलरुः प्रोन्मत्कटिः निम्ननाभिः स्थूलकुक्षी पीनभक्ष्या बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोश्चलम्बनाशिकः भग्नवामरदस्तुङ्गसभ्यदन्तो महाहनुः दृश्यनेत्रत्रयः शूर्पकर्णो निबीडमस्तकः स्तवकाकारकुम्भाग्रो रत्नमौली निरङ्कुशः सर्पहारकटिसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटिरकटाकः सर्पग्रैवेयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजो भरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तक्षणो रक्तकारो रक्तताल्योष्ठपल्लवः श्वेतः श्वेताम्बरधरः श्वेतमाल्यविभूषणः श्वेतपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्य सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणं सर्वदैकाकरः सार्ङ्गी बीजपूरी गदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलः शाली मञ्जरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैकाकरो वशी अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुधः पुरण्पात्रीकम्बुधारो विधृताली समुद्गकः मातुलिङ्गाधरश्च्युतकलिकाभृत्कुठारवान् पुष्करस्थस्वरणघटी पुरणरत्नाभिवर्षकः भारती सुन्दरीनाथो विनयकारतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रामेश पूर्वाङ्गो दक्षिणो मा महेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोद प्रमोज्जनः समेधित समृद्धि श्रीरुद्धि सिद्धि प्रवर्तकः दत्तसौमुख्य सुमुखः कान्तिकन्दलिताश्रयः मदनापत्यश्रिताङ्घ्रीकृत्तदौर्मुख्य दुर्मुखः विघ्नसम्पल्लवोपघ्न सेवन्निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्ति सत्कृतः तीव्रप्रसन्ननयनो ज्वालिनी पालितैकधृत् मोहिनी मोहन भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्र श्रीरधिष्ठिता वसुन्धरः वसुन्धरा मदोन्नद्ध महाशङ्खनिधि प्रभुः नमद्वसुमति मौळि महापद्मनिधि प्रभुः सर्वसद्गुरु संसेव्यः स्वचिस्केशहृदाश्रयः ईशानमूर्ध देवेन्द्र शिखा पवननन्दनः अग्रप्रत्यग्रनयनो दिव्यस्त्राणं प्रयोगवित् ऐरावतादि सर्वाशा वारणाभरणप्रियः वज्राद्यस्त्र परिवारो गणचण्ड समाश्रयः जया जय परिवारो विजया विजयावः अजिताचित पादाब्जो नित्य नित्यावतंसितः विलासिनी। कृतोल्लासः सौन्धि सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गल सुमङ्गलः। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी कामनः काम मालिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरी पतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्रीमुद्रितपादाब्जो हुं बीजतुङ्गशक्तिकः। विश्वदीजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावास मदघूर्णितलोचनः। उच्छिष्ट गण उच्छिष्ट गणेशो गणनायकः। सर्वकालिक संसिद्धिर्नित्यशैवो दिगम्बरः। अनपायोऽनन्तदृष्टिर्प्रमेयो अजरामरः। अनाविलो प्रतिरथो ह्यच्युतो मृतमक्षरम्। अप्रतर्क्यो क्षयो जयो नाधारो नामयो मलः। अमोघो सिद्धिरद्वैतमघोरो प्रमिताननः। अनाकारब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुकेतन आशापूरक आखु महारथः। इक्षुसागर मध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापानिसेवितः। इन्द्रगोपसमान श्रीरिन्द्रनीलसमद्युतिः। इन्दिवरदलश्याम इन्दुमण्डलनिर्मलः। इदं प्रिय इडभाग इराधामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानश्रुत इतिह। ईषणात्रयकल्पान्त इहमत्र विवर्जितः। उपेन्द्र ऊढुभृन्मौलिरुण्डेरकबलिप्रियः। उन्नतानन्द उत्तुङ्ग उदर त्रिदशाग्रणिः। ऊर्जसानुस्मलमद ऊहापोह दुरासदः। ऋग्यजुसामसम्भूतिर्वृद्धिसिद्धिप्रदायकः। ऋजुचितैकसुलभऋणत्रयविमोचकः। लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां। लुप्तशिर्विमुखार्चानां लुतविस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेधिताखिलसंशयः। ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः। ऐरमदसमन्वेष ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधिपतिः। औदार्यनिधिरौद्धत्य धुर्य औन्नत्यनिःश्वनः। अङ्कुशः सुरनागानामङ्कुशः सुरविद्विषः। असमस्तविसर्गान्तपरेषु परिकीर्तितः। कमण्डलुधरः कल्पकपर्दिकलभाननः। कर्मसाक्षी कर्मकर्ता कर्म कर्मफलप्रदः। कदम्बगोलकाकारः कुष्माण्डगणनायकः। कारुण्यदेहकपिलः कथकः कटिसूत्रभृत्। खर्वखड्गप्रियः खड्गखन्तन्तस्थखनिर्मलः। खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासः। गुणाढ्यो गहनो गस्थो गद्यपद्यसुधार्णवः। गद्यगानो प्रियो गर्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः। गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः। घण्टाघर्घरिकामाली घटो कुम्भो घटोदरः। चण्डश्चण्डेश्वरसुहृच्चण्डीशश्चण्डविक्रमः। चराचरपतिश्चिन्तामणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः। जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः। जपो जप परो जप्यो जिह्वा सिंहासन प्रभुः। झलज्झलोल्लसद्गान झङ्कारी भ्रमराकुलः। झङ्कारस्पारसङ्ग्रावश्झङ्कारी मणिनूपुरः। ढद्वयी पल्लवान्तःस्था सर्वमन्त्रैकसिद्धिदः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्का। तत्त्वनिदानमुदितो ढौकढुण्डी विनायकः। तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणु प्रियः स्थाता स्थावरं जङ्गमं जगत्। दक्षयज्ञप्रमोथनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः। दन्तप्रभिन्न भ्रमालो दैत्यवारणदारणः। दंष्ट्रलग्नद्वीपघटो देवार्थनृगजाकृतः। धनधान्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः। नन्द्यो नन्दीप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यनित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदम्। परात्परः पशुपतिः पशुपाशविमोचकः। पूर्णानन्दः परानन्दः पूरणपुरुषोत्तमः। पद्मप्रसन्ननयनः प्रणता ज्ञानमोचनः। प्रमाणप्रत्ययातीतः प्रणतार्भिनिवारणः। फलहस्तः फणिपतिः फेत्कारः फाणिताप्रियः। बाणशीताङ्घ्रियुगालो बालकेली कुतूहली। ब्रह्म ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। ब्रह्मोत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। ब्रह्मन्नादाग्रचित्कारो ब्रह्मण्डावलिमेखलः। वृक्षेव दत्तलक्ष्मीको भर्गो भद्रो भयापः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमभमनोरमः। मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः। महाबालो महावीर्यो महाप्राणो महामनः। यज्ञो यज्ञपतिर्यज्ञ गोप्ता यज्ञफलप्रदः। यशस्करो यगो गम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लानप्रियो लक्ष्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतः चक्षुर्विधाता विश्वतमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विश्वबन्धन निष्कम्भाधारो विश्वेश्वर प्रभुः। शब्द ब्रह्म समप्राप्यः शम्भुशक्तिर्गणेश्वरः। शास्ता शिखाग्रनीलयः शरण्यः शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः। संसारवैद्यः सर्वज्ञ सर्वभेषजभेषजः। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरिता महाकुम्भः सदा सद्व्यक्तिदायकः। साक्षी समुद्रमथनः स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्ति पिशाचीशो हवनं हव्यकव्यभुक्। हव्यो हूता प्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपः क्षमाभर्ता क्षमा परपरायणः। क्षिप्रक्षमाकरः क्षमानन्दः कौणिः सुरद्रुमः। धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीर श्रीपदो विजयप्रदः। सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादी मुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निवेशस्तत्परः क्षणः। घटीमुहूर्तं प्रहारो दिवनक्तमहर्निशम्। पक्षमासो यनं वर्षो युगं कल्पो महालय। राशिस्तारातिथिर्योग वारः कारणं शकं। लग्नं होरा कालचक्रं मेरु सप्तर्षयो। संशयो ध्रुवः। राहुर्मन्दा कविर्जीवो बुधो भैमो शशी रविः। कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत्। भूरपोऽग्निमरुद्व्योमाहङ्कृति प्रकृति पुमान्। ब्रह्म विष्णु शिवो रुद्र ईशः शक्तिः सदाशिवः। त्रिदशा पितरः सिद्धा यक्षरक्षंसि किन्नरः। सद्य विद्याधरा भूता मनुष्या पशव खगः। समुद्रः सरितः शैला भूतं भव्य भवद्भवः। सङ्ख्यं पातञ्जलयोगः पूरणानि श्रुतिस्मृतिः। वेदङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखनासं भागवतं शाश्वतं पञ्चरात्रकं। शैवं पाशुपतं कालामुखं भैरवशासनं। शाक्तं वैनायकं सौरं जैनमार्हत संहिता। सदा सद्व्यक्तमव्यक्तं सचेतनमचेतनं। बन्धो मोक्ष्य सुखं भोगो योगो सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा स्रौ षड् वौ षड् वषड् नमः। ज्ञानं विज्ञानमानन्दो बुधः संविच्छमो यमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकनेकस्वरूपधृक्। द्विरूपो द्विभुजो द्विक्षो द्विरदो द्विपरक्षकः। द्विमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः। त्रिधामात्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो ब्रूति परिभ्रूति प्रवर्तकः। चतुर्थी पूजन प्रीतश्चतुर्थी तिथि सम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चस्य पञ्चकृत्यकृत्। पञ्चधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकारः पञ्चप्राणवभावितः। पञ्चब्रह्ममयस्फूर्तिः पञ्चवरणवारितः। पञ्चभाष्य प्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठ षट्चक्रधाम षड्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाद्रगः। षण्मुख षण्मुख भ्राता षट्शक्ति परिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मि भयभञ्जनः। षट्तर्कदूर षट्कर्म निरतः षड्रसाश्रयः। सप्तमातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तशक्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तछन्दोनिधि सप्तहोता सप्तस्वराश्रयः। सप्तब्धिकेलिकासारः सप्तमातृनिसेवितः। सप्तछन्दो मोदनादः सप्तछन्दो मखप्रभुः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायक। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। नवनागासनाध्यासी नवनिध्यनुशासिता। नवद्वारपुराधारो नवधारनिकेतनः। नवनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथ महानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृत्। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षर महामन्त्री दशशाव्यापि विग्रह। एकादशादिभिरुद्रैः स्तुत एकादशाक्षरः। द्वादशो दण्डदोर्दण्डो द्वादशान्तनिकेतनः। त्रयोदशाभिधा भिन्न विश्वदेवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दश। चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः। साम पञ्चदशः पञ्चदशी शीतांशु निर्मलः। षोडशाधारनिलयः षोडश स्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदशः सप्तादशाक्षरः। अष्टादश द्वीपपतिरष्टादश पुराणकृत्। अष्टादशौषधि सृष्टिरष्टादश विधिस्मृतः। अष्टादश लिपि व्यष्टि समष्टि ज्ञानकोविदः। एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः। चतुर्विंशति तत्त्वात्मा पञ्चविंशाख्य पुरुषः। सप्तविंशति तारेशः सप्तविंशति योगकृत्। द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः। षट्त्रिंशत्तत्त्वसम्भूतिरष्टात्रिंशत्कलातनुः। नवदेकोनपञ्चाशन्मरुद्वर्गनिरर्खलः। पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। पञ्चाशद्विष्णुशक्तिशः पञ्चाशन्मातृकालयः। द्विपञ्चाशद्वपुः श्रेणी त्रिषष्ट्यक्षरसंशयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टि महासिद्ध योगिनी वृन्दवन्दितः। अष्टषष्टि महातीर्थ क्षत्रभैरव भावनः। चतुर्नवति मन्त्रात्मा षण्णवत्यधिक प्रभुः। शतानन्दः शतधृतिः शतपत्रायते क्षणः। शतानीकः शतमाखः शतधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणभूषणः। सहस्रशीर्षपुरुषः सहस्राक्ष सहस्रपात्। सहस्रनाम संस्तुत्य सहस्राक्षबलापः। दशसहस्रफणभृत्फणिराजकृताशनः। अष्टाशीतिसहस्राद्य महर्षिस्तोत्रयन्त्रितः। लक्ष्याधीश प्रियाधारो लक्ष्याधार मनोमयः। चतुर्लक्ष्य जपप्रीतश्चतुर्लक्ष्य प्रकाशितः। चतुरशीतिलक्षाणं जीवनं देह संस्थितः। कोटिसूर्य प्रतीकाशः कोटिचन्द्रांशु निर्मलः। शिवभवाधुष्टकोटि विनायक धुरन्धरः। सप्तकोटि महामन्त्र मन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटि सुरश्रेणी प्रणतपादुकः। ॐ अनन्त नामानन्त श्रीरनन्तानन्त सौख्यदाः। ॐ श्री महागणपतये नमः। ॐ।